श्रीमद् वाग्भट विरचितम् अष्टांग हृदयं सूत्रस्थानं चैप्टर 3 ऋतुचर्या अध्यायः। श्लोकः। ऋतवो दक्षिणायनं वर्षादयो विसर्गश्च यद्बलं विसृजत्ययं सौम्यत्वादत्र सोमो हि बलवान् हीयते रविः मेघवृष्ट्यनिलैः शीतैः शान्ततापे महीतले स्निग्धाश्चेहाम्ललवणा मधुरा बलिनो रसाः। समासः। वर्षः आदौ येषां ते वर्षादयः बलम् अस्य अस्ति इति बलवान् मेघवृष्ट्यनिलैः मेघश्च वृष्टिः च अनिलः च तैः शान्तः तापः यस्मिन् तस्मिन् यस्य तस्मिन् शान्ततापे मह्यः तलेः महीतले अम्ल च लवण च मधुरः च अम्ललवणमधुराः। सन्धिः। आग्नेयममृतवः प्लस दक्षिणायनम् आग्नेयममृतवो दक्षिणायनं विसर्गसन्धिः हसि च वर्षादयः प्लस विसर्गश्च वर्षादयो विसर्गश्च विसर्गसन्धि हसि च विसर्गः प्लस च विसर्गश्च विसर्ग तथा श्चुत्वसन्धि स्तोश्चुना श्चुः विसृजति प्लस अयं विसृजत्ययं यण संधि ईको यणचि यत् प्लस बलं यद् बलं जश्च संधि हि जलां जशो अन्ते यद् बलं प्लस विसृजत्ययं यद् बलं विसृजत्ययम् अनुस्वार संधिः मो अनुस्वारः विसृजति प्लस अयं विसृजत्ययं यण संधि इको यणचि सौम्यत्वात् प्लस अत्र सौम्यत्वादत्र जश्च संधिः जलां जशो अन्ते सोमः प्लस हि सोमो हि विसर्ग संधिः हसि च स्निग्धाः प्लस च स्निग्धाश्च श्चुत्व संधि स्तोश्चुनः श्चुः च प्लस इह चेह गुण संधि आद्गुणः इह प्लस अम्ललवण मधुराः इहाम्ललवण मधुराः सवर्ण दीर्घ संधि अकः सवर्णे दीर्घः बलिनः प्लस रसाः बलिनो रसाः विसर्ग संधि हसि च संधि इनसाइड समासः। दक्षिण प्लस आयनम दक्षिणायनम सवर्ण दीर्घ संधि अकः सवर्णे दीर्घः वृष्टि प्लस अनिलैः वृष्ट्यनिलैः यण संधि ईगो यणचि वर्षा प्लस आदयः वर्षादय सवर्ण दीर्घ संधि अकः सवर्णे दीर्घः। अंतर्लिंग विभक्ति वचनानि। ऋतवः उकारांत पुल्लिंग प्रथमा विभक्ति बहुवचनम दक्षिणायनम अकारांत नपुंसकलिंग प्रथमा विभक्ति एकवचनम सौम्यत्वात् अकारांत नपुंसकलिंग पंचमी विभक्ति एकवचनम अत्र अव्ययः सोमः अकारांत पुल्लिंग प्रथमा विभक्ति एकवचनम हि अव्ययः बलवान् तकारांत पुल्लिंग प्रथमा विभक्ति एकवचनम रविः इकारांत पुल्लिंग प्रथमा विभक्ति एकवचनम मेघवृष्ट्यनिलैः अकारांत पुल्लिंग तृतीय विभक्ति बहुवचनम मेघः अकारांत पुल्लिंग प्रथमा विभक्ति एकवचनम वृष्टिः इकारांत स्त्रीलिंग प्रथमा विभक्ति एकवचनम अनिलः अकारांत पुल्लिंग प्रथमा विभक्ति एकवचनम शीतैः अकारांत पुल्लिंग तृतीय विभक्ति बहुवचनम शान्ततापे अकारांत पुल्लिंग सप्तमी विभक्ति एकवचनम महीतले अकारांत पुल्लिंग सप्तमी विभक्ति एकवचनम स्निग्धाः अकारांत पुल्लिंग प्रथमा विभक्ति बहुवचनम च अव्ययः इह अव्ययः अम्ललवण मधुराः अकारांत पुल्लिंग प्रथमा विभक्ति बहुवचनम बलिनः नकारांत पुल्लिंग प्रथमा विभक्ति बहुवचनम रसाः अकारांत पुल्लिंग पंचमी विभक्ति बहुवचनम प्रथमा विभक्ति बहुवचनम। पदार्थः ऋतवः सीजन्स दक्षिणायनम moving to southern hemisphere
Varshadayah, Varsha, etc. Visarga, Visargakala. Yad Balam, the strength. Visrajati, leaves. Ayam, that. Saumyatvad, because of moisture or softness. Atra, here. Somaha, the moon. He, certainly. Balavan, powerful. Hiyate, reduced. Ravihi, sun. Megha Vrishyanilaihi, with cloud, wind and rain. Shitaihi, with the coolness. Shanta Tape, when the hotness is reduced. Mahitale, on the earth. Snigdaha, soft moisture. Amla Lavana Madhuraha, Amla Lavana and Madhura. Balinaha, most predominant. Rasaha, tastes. Anvayaha. Varshadayaha Visargaha cha bhavati yad ayam balam visrajati. Shitaihi Meghavrishyanilaihi Shantatape Mahitale Saumyatvad Somaha Balavan Bhavati Ravihi Hiyatehi Atra Snigdaha Amla Lavana Madhuraha Rasaha Balinaha cha bhavanti. Arthaha. The season starting from Varsha, Sharat and Hima are called Visarga Kala, as these seasons adds the strength to the things on the earth. The earth, which is cooled with the cool cloud, rain and wind, increases the coolness, and thereby the moon becomes strong. This reduces the hotness of the sun also. Here in these seasons, the moisture tastes like Amla, Lavana and Madhura become more predominant.